दिनाङ्के अमेरिका देशे मेरीलैंड प्रदेशे जन्म प्राप्तवान्। तस्य माता डिबोरा फेल्प्स्, पिता माइकल फेल्प्स्। तस्य बाल्यं सुन्दरं नासीत्, यतः तस्य माता पितरौ विच्छेदितौ। सप्तमे वर्षे फेल्प्स् तरणम् आरब्धवान्। दशमे वयसि श्रद्धावञ्चित अत्युत्साह रोगेण सः पीडितः। तदा एव राष्ट्रीय विक्रमम् साधित्वा बॉब बौमान् शिक्षकस्य समीपे तरणं शिक्षणं प्राप्तवान्। 15 वर्षे ओलंपिक अर्हता प्राप्तवान्। अतीव बाल वयस्कः फेल्प्स् एव, परन्तु सः पदकं न जितः, तथापि पंचम स्थानं प्राप्तवान्। विश्व विक्रमण अभ्यासे फेल्प्स् विश्व विक्रमं 200 मीटर बटरफ्लाई क्षेत्रे साधनं कृत्वा विश्व विजेता अभवत्। एतत् साधनं कृत्वा माइकल फेल्प्स् एव अतीव बालः। एथेन्स ओलंपिक्स क्रीडायां 4 स्वर्ण पदकानि 2 कांस्य पदके जित्वा प्राप्य अतीव सफल ओलंपिक क्रीडापटुः फेल्प्स् एव। ओलंपिक इतिहासे भारत देशे बीजिंग नगरे 9 स्वर्ण पदकं जितं। तदा माइकल फेल्प्स् एकः 8 स्वर्ण पदकानि जितवान्। तत्र 7 विश्व विक्रमः, 1 ओलंपिक विक्रमः खण्डितः अभवत्। लंडन ओलंपिक्स क्रीडायां 4 सुवर्ण पदकानि 2 रजत पदकं प्राप्य ओलंपिक इतिहासे अतीव शोभितः ओलंपिक क्रीडापटुः फेल्प्स् अभवत्। येन 22 पदकानि, यत्र 18 सुवर्ण पदकानि सन्ति। रियो ओलंपिक्स क्रीडायां 5 सुवर्ण पदकानि, 1 रजत पदकं प्राप्नोति। अहम् आशां करोमि एतादृश क्रीडकः भारतदेशेऽपि जन्म प्राप्नोति इति। धन्यवादः।